నా పేరు మనస్వి. నేను ఈరోజు గట్టిగా చెప్పు. నేను ఈరోజు నా 6 చాప్టర్ టెస్ట్ ఇస్తున్నాను. మా అమ్మ పేరు జగదీశ్వరి. మా నాన్న పేరు మారుతి. ओम श्री कृष्णाय परमात्मने नमः। अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोत्यः स सन्न्यासी च योगी च न निरग्निर्न च क्रियः। यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव। न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन। आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हिनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानं नात्मानमवसादेत्। आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः। सुहृन्मित्रायुदासीना मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सततम् आत्मानं रास्य स्थितः एकाकी यतचित्तात्मा निराशीरपरिग्रहः। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जे योगमात्मविशुद्धये समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्स्थं स्थामधिगच्छति। नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यथा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा। यथा दीपो निवातस्तः नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः। यत्रो परमते चित्तं निरुद्धं यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मन् तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगं योगसंज्ञितं स निश्चयेन योक्तव्यः योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समं ततः शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते। अत्यन्तं सुखमश्नुते ये ये हि संस्पर्शजा सुखमात्यन् सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः। यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं निग्रहं मन्ये वायुरिव सुदुष्करम्। జై గురుదత్త మనస్వి. మళ్ళీ చెప్పు. యో మాం పశ్యతి यो సర్వత్ర
यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सचमेन प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायुरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गुह्यति असंयतात्मना असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः श्री अर्जुन उवाच अयतिश्चध्वयोपेतः योगाच्चलितमानसः अप् अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाभावो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः तदन्यः संशयस्यास्य छेत्तान्न ह्युपपद्यते तदन्यः प्राप्य पुण्यकृत् प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्ट మా శ్లోకం మిస్ చేసావమ్మా, జంప్ అయ్యావు. మళ్ళీ చెప్పు. ఏ తన్మే సంశయం కృష్ణ అక్కడి నుంచి రా. एतन्मे संशयं कृष्ण एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य छेत्ता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतं तात गच्छति प्राप्य पुण्यकृतां लोकानुषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं वियोगं योगसंज्ञितं सनिष्ठयेन योक्तव्यः योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वा ఎక్కడికి వెళ్ళిపోయావు మనసు? తత్ర సంబుద్ధి సంయోగం. तत्र तं बुद्धिसंयोगं वियोगं योगसंज्ञितं सनिष्ठयेन ఇక్కడ పోతుంది, योक्तव्यः ఇక్కడే పోతుంది. రెండో పాదం మిస్ అయితే ఎక్కడికో వెళ్ళిపోతున్నావు. తత్ర తం బుద్ధి సంయోగం లభతే పౌర్వదేహికం. तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो वा तमे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः జయ గురుదత్త మనస్వి. శ్రీ కృష్ణార్జున, కృష్ణార్జున కాదు కృష్ణార్జున. వట్రసుడి కదా, కాకి వట్రసుడి. కృష్ణార్జున. బాగా చెప్పావమ్మా. చిన్న చిన్నవి సరి చేసుకోవాలి. చిన్న చిన్న మిస్టేక్స్ అవి సరి చేసుకుంటే సరిపోతుంది. ఒకసారి తత్రైక అగ్రం మనః కృత్వా చెప్పు. तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जेत् योगमात्मविशुद्धये యాత్. ఇక్కడ యుంజ్యాత్.
అది కంప్లీట్ గా తీసుకోవాలి, అది తీసుకోలేదు, ఇప్పుడు కూడా మిస్ అయింది. ఓకే. యుంజ్యాత్. 30 శ్లోక. యోమాం పశ్యతి సర్వత్ర. అది మిస్ చేసావు, అది చూసుకో. యోమాం పశ్యతి సర్వత్ర. ఇవన్నీ ఇంపార్టెంట్ శ్లోకాస్. 30 నుంచి 40 వరకు కన్ఫ్యూజ్ అవుతున్నావు నువ్వు అన్నాను, అన్నట్టుగానే కొంచెం అయ్యావు. ఉమ్, 35వ శ్లోక ఒకసారి చెప్పు. ఆ, అస్ అసంశయం మహాబాహో చెప్పు. అసంశయం శ్రీ మహాబాహో. భ- श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गुह्यति। గృహ్యతి కాదు, గృహ్యతే. वैराग्येन च गुह्यते। గృహ్యతే. తి అని చెప్పావు అప్పుడు కూడా అదే. 38. కచ్చిన్నో భయ విభ్రష్ట. कच्छिन्नो भयविभ्रष्टः कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति। अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि। ఇప్పుడైతే అలా చెప్పావు, కానీ ఇందాక ఫ్లోలో వచ్చేసింది మహాబాహో అన్నావు, బాకి మహాప్రాణం పెట్టావు. ఉం? చిన్న చిన్నవి కరెక్షన్ కంపల్సరీ చేసుకోవాలి. 40 శ్లోక మిస్ అయిపోయి 41కి వెళ్ళిపోయావు. శ్రీ భగవాను వాచ పార్థ నైవేహ నాముత్ర. ఈ 30 నుంచి 40 లోపే అవుతున్నాయి, చూసుకోమ్మా కొంచెం. ఉం? శ్లోక ఒకసారి 42 చెప్పు. అథవా యోగినామేవ. अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम्। ఇక్కడ ఏతద్ధి, ధీకి మహాప్రాణం ఉంది. ఏతద్ధి దుర్లభతరం. ఉం? ఓకే. ఏతద్ధి ని గట్టిగా పలకాలి. 43 లాస్ట్. తత్ర తం బుద్ధి సంయోగం చెప్పు. तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन। ఇది కొంచెం ఇంతక రెండో పాద కొంచెం వేరేగా ఏమో ఏదో మిస్ అయినట్టుంది ఇక్కడ, అందుకే. సరేనా. ఈ 30 నుంచి 40 వరకు కొంచెం ఇంకొంచెం ప్రాక్టీస్ చెయ్యి. ఉం? ఓకే. ఓకే, బాగా చెప్పావు. జై జై గురుదత్త. గురుదత్త.